शिवेन वचसा त्वा गिरिशाच्च वदामसि अदानः सर्वमिज्जगत यक्ष्मगुं सुमना असत् अद्य वाचदति वक्ता प्रथमो दैव्य ऋषभ अहीतुश्च सर्वान् जम्भयन् सर्वास्तयातु धान्यः असो यस्ताम्र अरुणवदमभिवाविलोहितः उतैनं गोपादृशन्नदृशन्नुदहार्यः उतैनमन्यदिशान् नमो रोहिताय स्तपदये वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिजाय कक्ष्याणां पदये नमो नमो वारिवस्त्रताय औषधीनां मध्यमाय च वकल्पाय च नमो बुद्धियाय च नमः स्वाभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः स्वच्छाय च वसान्याय च नमो नमस्त्रवाय च प्रतिश्रवाय च नमः आसुजेनाय च सुरताय च नमः शूराय च अविन्दते च नमः वर्मिणे च वरोधिने च नमः बिल्मिने च वजिने च नमो दुन्दुभ्याय च हरण्याय च नमः दृष्टवे च प्रवृषाय च नमः दूताय च प्रहिताय च वे च नमस्वायुधाय च सुदन्वने च नमः सत्याय च मत्याय च नमः कार्त्याय च नीप्याय च नमः सोत्याय च सरस्याय च नमो नाहत्याय च वैशन्ताय च नमो मेघ्याय च विद्युत्याय च नमः इन्द्रियाय च दत्याय च नमो वाक्याय च रेश्म्याय च वाक्सुवाय च हर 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 काल हर दुःख हर पाप हर कष्ट हर रोग हर शत्रु हर नमः स्वामाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्खाय च नमः उग्राय च भीमाय च नमः अग्रे वदाय च दूरे वदाय च नमः हन्त्रे च हनीयसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च लाद्याय च नमः शिष्याय च भेन्याय च नमः सिकत्याय च प्रवाक्याय च नमः हिरण्याय च प्रपत्याय च नमः किगुंशलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमः परेष्ठाय च नूर्ण्याय च नमः पर्ण्याय च नमः पगुरमानाय च विघ्नते च नमः आख्यदते च प्रख्यदते च नमः वक्किरिकेभ्यो हृदयेभ्यो नमः विक्षीणकेभ्यो नमः विचिन्वस्केभ्यो नमः निर्हतेभ्यो द्रापे अंधसस्पदे दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर् येषां इमागुं यद्वीराय प्रवरामहे मतिं यथा न Oh